राम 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 मनोजवं मारुततुल्यवेकं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि बुद्धिर्बलं यिशो धैर्यं निर्भयत्वमरोगदा अजाढ्यं वाक्पडुत्वं च स्मरणात् भवेत् प्रथमो हनुमन्नामद्वितीयो भीम एव च पूर्ण प्रज्ञस्तृतीयस्तु भगवत्कार्यसाधक हनुमान् अञ्जनासूनु वायुपुत्रो महाबल रामेष्टभल्गुनसख पिङ्गाक्षोमिदविक्रम उदधिक् क्रमणश्चैव सीतासन्देशकारकलक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वदशैतानि नामानि कपीन्द्रस्य महात्मन स्वापकाले प्रबोधे च यात्रा काले च य पठेत् न भयं विद्यते तस्य सर्वत्र विजयी भवेत् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कबीशमक्षहङ्गारम् वन्दे लङ्गाभयङ्करम् आञ्जनेयमतिपाडलाना काञ्चनाद्रिकमनीयविग्रहं पारिजातरुमूलवासिनं भावयामि पवमाननन्दनं मारुति पाण्डवो भीम कौन्देय कौन्देयकृष्णदूतश्च भीमसेनो महाबल जरासन्दान्दकुवीरो विनाशक, द्वादशैतानि नामानि भीमस्य नियतं पठन् आयुरारोग्यमैश्वर्यम् अरिपक्षक्षयं लभेत् पूर्णप्रज्ञो ज्ञानदाता मध्वोद्वस्तदुरागम त्वज्ञो वैष्णवाचार्यो व्यासशिष्यो यदीश्वर शुभतीर्थाभिधानश्च जिदामित्रोजितेन्द्रिय श्रीमदानन्दतीर्थसन्नाम्ना एवं द्वादशकं जपेत् लभदे वैष्णवीं भक्तिं गुरुभक्तिसमन्वितां देहबुद्ध्यादुदासोह जीवबुद्ध्यात्वदंशक आत्मबुद्ध्या त्वमेवाहम् इति मे निश्चितामदि लोकाभिरामं प्रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं तं श्रीरामचन्द्रं शरणं प्रबध्ये इति श्री आञ्जनेयस्तोत्रं सम्पूर्णम् आञ्जनेयस्तोत्रं सम्पूर्णम् आञ्जनेयस्तोत्रं सम्पूर्णम् ओ रा रा